अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां ಸದಾ ಹೃದಿ. ನಾದ ಪದ್ಧತಿಯಲ್ಲಿ 461ನೇ ಶ್ಲೋಕದಿಂದ 480ರ ತನಕ ನಿನ್ನೆ ಆಗಿರೋದು 20. ಅದಕ್ಕಿನ್ನೊಂದು 440ರಿಂದ 460, ಸರಿನಾ? ಲಫಲ ಮಾಡ್ತಾ ಇದ್ದೀರಾ? ಅದನ್ನ ಜೊತೆಯಲ್ಲಿ ಹೇಳುವಂತದ್ದು. ಫಸ್ಟ್ 441ರಿಂದ 460, 460ರಿಂದ 482ನೇ ಸಲ ಹೇಳಿ ಆಮೇಲೆ ಮುಂದಕ್ಕೆ ಹೋಗೋಣ. ಶ್ರೀರಂಗನಾಥ ದಿವ್ಯಮಣಿ ಪಾದಕಾಭ್ಯಾಂ ನಮಃ. ನಾದ ಪದ್ಧತಿ 441. ಗರ್ಭೋಪಲೈರ್ಗಮನ ವೇಗವಶದ್ವಿಲೋಲೈಃ ವಾಚಾಲಿತಾ ಮಧುವಿದೋ ಮಣಿಪಾದುಕೆ ತ್ವಂ ಪ್ರಸ್ತೌಷಿ ಭಾವಿತಧಿಯಾಂ ಪತಿದೇವಯಾನೆ ಪ್ರಸ್ಥಾನಮಂಗಲ ಮೃದಂಗ ವಿಶೇಷಘೋಷಂ ಪರ್ಯಂಕಮಶ್ಚಿತವತೋ ಮಣಿಪಾದುಕೆ ತ್ವಂ ಪಾದಂ ವಿಹಾಯ ಪರಿಕಲ್ಪಿತಮೌನಮುದ್ರಾ ಶ್ರೋತುಂ ಪ್ರಭೋರವಸರಂ ದಿಶಜೀವ ಮಾತಃ ನಾಭಿ ಸರೋಜಶೈತಾರ್ಭಕಸಾಮಗೀತಿಂ ಭೋಗಾಯ ದೇವಿ ಭವತಿ ಮಣಿಪಾದುರಕ್ಷೇ ಪದ್ಮಾ ಸಹಾಯಮಧಿರೋಪ್ಯ ಭುಜಂಗತಲ್ಪೇ ವಿಶ್ವಸ್ಯ ಗುಪ್ತಿಮಧಿಕೃತ್ಯ ವಿಹಾರಹೀನಾ ವಾಚಂ ಯಮಾ ಕಿಮಪಿ ಚಿಂತಯತೀವ ಕಾರ್ಯಂ ನಿತ್ಯಪ್ರಬೋಧ ಸುಭಗೇ ಪುರುಷೇ ಪರಸ್ಮಿನ್ ನಿದ್ರಾಮುಪೇಯುಷಿ ತದೇಕ ವಿಹಾರಶೀಲಾ ಮಂಜುಸ್ವನಂ ವಿಜಹತಿ ಮಣಿಪಾದುಕೆ ತ್ವಂ ಸಂವೇಶಮಿಚ್ಛಸಿ ಪರಂ ಚರಣಾಂತಿಕಸ್ಥಾ ಲಾಸ್ಯಂ ವಿಹಾಯ ಕಿಮಪಿ ಸ್ಥಿತಮಾಶ್ರಯಂತಿ ರಂಗೇಶ್ವರೇಣ ಸಹಿತ ಮಣಿಮಂಟಪೇಷು ಮಂಜುಸ್ವನೇಷು ವಿರತೇಷ್ವಪಿ ವಿಶ್ವಮೇತತೆ ಮೌನೇನ ಹಂತ ಭವತಿ ಮುಖರೀಕರೋತಿ ವಿಸ್ಮಾಪಿತೇವ ಭವತಿ ಮಣಿಪಾದರಕ್ಷೇ ವೈರೋಚನೇರ್ವಿತರಣೇನ ತಥಾ ವಿಧೇನ ಏತಾವತಾಳಮಿತಿ ದೇವಿ ಗೃಹೀತ ಪಾದ ನಾಥಂ ತ್ರಿವಿಕ್ರಮಮವಾರಯತೇವ ನಾದೈಃ ತ್ರಿವಿಕ್ರಮಂ ಅವಾರಯತೇವ ತ್ರಿವಿಕ್ರಮಮವಾರಯತೇವ ನಾದೈಃ समानिरङ्गनृपतिः सरसं च गीतं लीलागतेषु विनिवारयति स्वतन्त्रः श्रोतुं तव श्रुतिसुखानि विशेषवेदी मञ्जूनि काञ्चन पदावनिषिञ्जितानि तत्तादृशीं प्रतयदा रुचिरां स्वरेखां वर्णाधिकेन मधुसूदन पादरक्षे पश्यन्ति चित्तनिकषे विनिवेश्य सन्तः मञ्जुस्वनेन तव नैगमिकं सुवर्णम् मुग्धस्य हन्त भवतीं स्तुवतो ममैतानि आकर्ण्य नूनमयथा यथ कल्पितानि इत्थं वदत्वमिति शिक्षयितुं प्रणादान् मञ्जूनुदीरयसि माधव पादुके त्वम् आदौ सहस्रमिति यत्सहसा मयोक्तं तुष्टोषतानिरवधिं महिमार्णवं ते आम्रेणयस्यत किमेतदमृश्यमाणा मञ्जुस्वनेन मधुजिन्मयि पादुके त्वम् परिमितपरिबर्हं पादुके सञ्चरिष्णौ त्वयि विनिहितपादे लीलया रङ्गनाथे नियमयति विपञ्चीं नित्यमेकान्तसेवी निशमयितुमुदारान् नारदस्ते निनादान्। विहरति विशिखायां रङ्गनाथे सलीलम् गमनवशविलोर्गैर्गर्भरत्नैः क्वणन्त्याह मणिवलयनिनादैर्मञ्जुलैस्ते दिशन्ति प्रतिवचनमुदारं पादुके पौरनार्यः। अनुकृतसवनीयस्तोत्रं शस्त्रां निनादैः अनुगतनिगमां त्वामास्थितो रङ्गनाथः। अनितरविबुधार्हं हव्यमास्वादयिष्यन् विशति चरणरक्षे यज्ञमाटं द्विजानां। चरणकमलमेतत् रङ्गनाथस्य नित्यं शरणमिति जनानां दर्शयन्ति यथावत्। प्रतिपदमपि हृद्यं पादुके स्वादुभावात् अनुवदति परन्ते नादमाम्नाय पङ्क्तिः। रहितभुजगतल्पे त्वत्सनाथे प्रजानां प्रतिभयशमनाय प्रस्थिते रङ्गनाथे। प्रथममुदयमानः पादुके तुर्यघोषात् प्रतिफलति निनादः पाञ्चजन्ये त्वदीयः। अकुलधरतनुस्त्वं संमितां यामपश्यः श्रुतिपरिषदि सस्याः सौरभं योजयन्ति। हरिचरणसरोजामोदसम्मोदितायाः प्रतिपदरमणीयाः पादुके ते निनादाः। धनुतनयनिहन्तुर्जैत्रयात्रानुकूले शरदुपगमकाले सत्यजनामापतन्ति। श्रुतिमधुरमुदारं शिक्षितुं ते निनादं परिहृतनिजवासाः पादुके राजहंसाः। विहरणसमयेषु प्रत्यहं रङ्गभर्तुः चरणनखमयोखैः सोत्तरीया विशुद्धैः। परिणमयसि नादं पादुके गर्भरत्नैः दमयितुमिव शिष्यान् दीर्घिका राजहंसान्। परिषदि विरतायां पादुके रङ्गभर्तुः परिजनमपवार्य प्रस्थितस्यावरोधान्। मणिनिकरसमुद्यन्मञ्जुनादापदेशात् अधिलपसि यथार्हं नूनमालोकशब्दम्। गुरुजननियतं तद्गोपिकानां सहस्रं दिनकरतनयायाः सैकते दिव्यगोपः। वशमनयदयत्नात् वंशनादानुयातैः तव खलु पदरक्षे तादृशैर्मञ्जुनादैः। 460 ಶ್ಲೋಕಗಳಾಯ್ತು. ಮುಂದಕ್ಕೆ 461 ಫುಲ್ ಸೆಂಟೆನ್ಸ್ ಅಂದ್ರೆ 2 ಲೈನ್ ಅನ್ನು ಹೇಳುವಂತದ್ದು. ನಿಜ ಪದ ವಿನಿವೇಶಾನ್ ನಿರ್ವಿಶೇಷ ಪ್ರಚಾರಾನ್ ಪರಿಣಮಯತಿ ಭಕ್ತಾನ್ ರಂಗನಾಥೋ ಯಥಾ ಮಾಂ. ನಿಜ ಪದ ವಿನಿವೇಶಾತ್ ನಿರ್ವಿಶೇಷ ಪ್ರಚಾರಾನ್ ಪರಿಣಮಯತಿ ಭಕ್ತಾನ್ ರಂಗನಾಥೋ ಯಥಾ ಮಾಂ. ಹೇಳ ಮಾಮ. ಹೇಳಿ ಹೇಳಿ. ನಿಜ ಪದ ವಿನಿವೇಶಾತ್ ನಿರ್ವಿಶೇಷ ಪ್ರಚಾರಾನ್ ಪರಿಣಮಯತಿ ಭಕ್ತಾನ್ ರಂಗನಾಥೋ ಯಥಾ ಮಾಂ. ಇತಿ ವಿಹರಣಕಾಲೇ ಮಂಜುಷಿಂಜ ವಿಶೇಷೈಃ ಹಿತಮುಪದಿಶಸೀವ ಪ್ರಾಣಿನಾಂ ಪಾದುಕೆ ತ್ವಂ. ಇತಿ ವಿಹರಣಕಾಲೇ ಮಂಜುಷಿಂಜ ವಿಶೇಷೈಃ ಹಿತಮುಪದಿಶಸೀವ ಪ್ರಾಣಿನಾಂ ಪಾದುಕೆ ತ್ವಂ. ಇತಿ ವಿಹರಣಕಾಲೇ ಮಂಜುಷಿಂಜ ವಿಶೇಷೈಃ ಹಿತಮುಪದಿಶಸೀವ ಪ್ರಾಣಿನಾಂ ಪಾದುಕೆ ತ್ವಂ. ಅಯಮಯಮಿತಿ ತೈಸ್ತೈಃ ಕಲ್ಪಿತಾನಧ್ವಭೇದಾನ್ ಪ್ರತಿಪದಮವಲೋಕ್ಯ ಪ್ರಾಣಿನಾಂ ವ್ಯಾಕುಲಾನಾಂ. ಅಯಮಯಮಿತಿ ತೈಸ್ಥೈ ಕಲ್ಪಿತಾನಧ್ವಭೇದಾನ್ ಪ್ರತಿಪದಮವಲೋಕ್ಯ ಪ್ರಾಣಿನಾಂ ವ್ಯಾಕುಲಾನಾಂ. ಅಯಮಯಮಿತಿ ತೈಸ್ತೈಃ ಕಲ್ಪಿತಾನಧ್ವಭೇದಾನ್ ಪ್ರತಿಪದಮವಲೋಕ್ಯ ಪ್ರಾಣಿನಾಂ. व्याकुलानां। चटुलमणिकलापैश्चौरिपादावनित्वं मुखरयसि विहारैर्मुक्तिघण्टापथाग्र्यम्। चटुलमणिकला कलाभैः शौरिपादावनि त्वं मुखरयसि विहारैर्मुक्तिघण्टापथाग्र्यम्। चटुलमणिकलापैः शौरिपादावनि त्वं मुखरयसि विहारैर्मुक्तिघण्टापथाग्र्यम्। पदकमलमुदारं दर्शयन्ती मुरारेः फलमधुरनिनादा गर्भरत्नैर्विलोलैः। पदकमलमुदारं दर्शयन्ती मुरारेः फलमधुरनिनादा गर्भरत्नैर्विलोलैः। पदकमलमुदारं दर्शयन्ते मुरारेः कलमधुरनिनादा गर्भरत्नैर्विलोलैः। विषमविषयतृष्णा व्याकुलानि प्रजानाम् अभिमुखयसि नूनं पादुके मानसानि। विषमविषयतृष्णा व्याकुलानि प्रजानाम् अभिमुखयसि नूनं पादुके मानसानि। विषमविषयतृष्णा व्याकुलानि प्रजानाम् अभिमुखयसि नूनं पादुके मानसानि। मधुरिपुपदरक्षे मन्दबुद्धौ मयि त्वाम् अनवधि महिमानं त्वत्प्रसादात् स्तुवानि। मधुरिपपदरक्षे मन्दबुद्धौ मयि त्वाम् अनवधि महिमानं त्वत्प्रसादात् स्तुवाने। मधुरिपुपदरक्षे मन्दबुद्धौ मयि त्वाम् अनवधि महिमानं त्वत्प्रसादात् स्तुवाने। मणिनिगरसमुत्तैर्मञ्जुनादैः कवीनाम् उपरमयसि तांस्तान् नूनमुत्सेकवादान्। मणिनिकरसमुत्थै मञ्जुनाथै कवीनाम् उपरमयसि तांस्तान् नूनमुत्सेकवादान्। मणिनिकरसमुत्तैर्मञ्जुनादैः कवीनाम् उपरमयसि तांस्तान् नूनमुत्सेकवादान्। शरणमुपगते त्वां शार्ङ्गिणः पादरक्षे सकृदिति विधिसिद्धं त्यक्तुकामे विमोहात्। शरणमुपगते त्वां शार्ङ्गिणः पादरक्षे सकृदिति विधिसिद्धं त्यक्तुकामे विमोहात्। शरणमुपगते त्वां शार्ङ्गिणः पादरक्षे सकृदिति विधिसिद्धं त्यक्तुकामे विमोहात्। प्रचलितमणिजालव्यञ्जितैः शिञ्जितैस्थैः पिञ्जितैः स्वैः साक्वावत्व शिञ्जितैः स्वैः अलमलमिति नूनं वारयस्यादरेण। प्रचलितमणिजालव्यञ्जितैः सिञ्जितैः स्वैः अलमलमिति नूनं वारयस्यादरेण। प्रचलितमणिजालव्यञ्जितैः शिञ्जितैः स्वैः अलमलमिति नूनं वारयस्यादरेण। विकलकरणवृत्तौ विह्वलाङ्गेः विलक्षं विलपति मयि मोहात् बिभ्रति शौरिपादम्। विकलकरणवृत्तौ विह्वलाङ्घे विलक्षं विलपति मयि मोहात् बिभ्रति शौरिपादम्। विकलकरणवृत्तौ विह्वलाङ्गे विलक्षं विलपति मयि मोहात् बिभ्रति शौरिपादम्। परिसरमधिगन्तुं पश्य पादावनित्वं प्रतिभयमखिलं मे भर्त्सयन्ती निनादैः। परिसरमधिगन्तुं पश्य पादावनित्वं प्रतिभयमखिलं मे भर्त्सयन्ती निनादैः। परिसरमधिगन्तुं पश्य पादावनित्वं प्रतिभयमखिलं मे भर्त्सयन्ते निनादैः। करणविगमकाले कालहुङ्कारशङ्की द्रुतफलमुपगच्छन् दत्तहस्तप्रियाभ्याम्। करणविगमकाले कालहुङ्कारशङ्की धृतपदमुपगच्छन् दत्तहस्तप्रियाभ्याम्। करणविगमकाले कालहङ्कारशङ्की द्रुतपदमुपगच्छन् दत्तहस्तप्रियाभ्याम्। परिणमयतु कर्णे रङ्गनाथः स्वयं नः प्रणवमिव भवत्याः पादुके मञ्जुनादम्। परिणमयतु कर्णे रङ्गनाथः स्वयं नः प्रणममिव भवत्याः पादुके मञ्जुनादम्। परिणमयतु कर्णे रङ्गनाथः स्वयं नः प्रणवमिव भवत्याः पादुके मञ्जुनादम्। कमलवनसखीं तां कौमुदीम् उद्वहन्तं सविधमुपनयन्ती तादृशं रङ्गचन्द्रम्। कमलवनसखीं तां कौमुदीमुद्वहन्तं सविधमुपनयन्ती तादृशं रङ्गचन्द्रम्। कमलवनसखीं तां कौमुदीमुद्वहन्तं सविधमुपनयन्ती तादृशं रङ्गचन्द्रम्। प्रलयदिनसमुत्थान् पादुके मामकीनान् प्रशमय परितापान् शीतलैश्यन्दितैः स्वैः। प्रलयदिनसमुत्थान् पादुके मामकीनान् प्रशमय परितापान् शीतलैः सिञ्जितैः स्वैः। प्रलयदिनसमुत्थान् पादुके मामकीनान् प्रशमय परितापान् शीतलैः शिञ्जितैः स्वैः। प्रशमयतु भयं नः पश्चिमश्वासकाले रहसि विहरणन्ते रङ्गनाथेन सार्धम्। प्रशमयतु भयं नः पश्चिमश्वासकाले रहसि विहरणन्ते रङ्गनाथेन सार्धम्। प्रशमयतु भयं नः पश्चिमश्वासकाले रहसि विहरणन्ते रङ्गनाथेन सार्धम्। नियतमनुविधत्ते पादुके यन्निनादो निखिलभुवनरक्षा घोषणा घोषलीला। नियतमनुविधत्ते पादुके यन्निनादो निखिलभुवनरक्षा घोषणा घोषलीलाम्। नियतमनुविधत्ते पादुके यन्निनादो निखिलभुवनरक्षा घोषणा घोषलीलाम्। त्रिकविनिहितहस्तं चिन्तयित्वा कृतान्तं गतवति हृदि मोहं गच्छता जीवितेन। त्रिकविनिहितहस्तं चिन्तयित्वा कृतान्तं गतवति हृदि मोहं गच्छता जीवितेन। त्रिकविनिहितहस्तं चिन्तयित्वा कृतान्तं गतवति हृदि मोहं गच्छता जीवितेन। परिकलयतु बोधं पादुके शिञ्जितं ते त्वरयितुमिव सज्जं त्वद्विधेयं मुकुन्दम्। परिकलयतु बोधं पादुके शिञ्जितं ते त्वरयितुमिव सज्जं त्वद्विधेयं मुकुन्दम्। परिकलयतु बोधं पादुके शिञ्जितं ते त्वरयितुमिव सज्जं त्वद्विधेयं मुकुन्दम्। उपघ्नं संवित्तेरुपनिषदो उपोद्घातवचनम् उपनिषदुपोद्घातवचनम् अवश्रावं श्रावं श्रुतिसुभगमन्तर्मणिरवम्। उपघ्नं संवित्ते उपनिषदुपोद्घातवचनम् तव श्रावं श्रावं श्रुतिसुभगम् अन्तर्मणिरवम्। उपघ्नं संवित्तेरुपनिषदुपोद्घातवचनम् तव श्रावं श्रावं श्रुतिसुभगम् अन्तर्मणिरवम्। विजृम्भन्ते नूनं मधुमदनपादावनि मम द्रवीभूतद्राक्षा मधुरिमधुरीणाः फणितयः। विजृम्भन्ते नूनं मधुमदनपादावनि मम द्रवीभूतद्राक्षा मधुरिमधुरीणा फणितयः। विजृम्भन्ते नूनं मधुमथनपादावनि मम द्रवीभूतद्राक्षा मधुरिमधुरीणाः फणितयः। विलासैः क्रीडन्तो निखिलजनचेतांसि विविधाः विहारास्ते रङ्गक्षितिरमणपादावनि मुहुः। विलासैः क्रीणन्तो निखिलजनवेतांसि विविधाः विहारास्ते रङ्गक्षितिरमणपादावनि मुहुः। विलासैः क्रीणन्तो निखिलजनचेतांसि विविधाः विहारास्ते रङ्गक्षितिरमणपादावनि मुहुः। विगाहन्ताम् अन्तर्मम विलुठदन्तर्मणिशिला खलात्कारं व्याजक्षरदमृतधारा धमनया। विगाहन्तामन्तर्मम विलुठदन्तर्मणिशीला मणिशिला दीर्घमड। विलुठदन्तर्मणिशिला फलात्कारव्याजक्षरदमृतधारा धमनयः धमनयः। विगाहन्ताम् अन्तर्मम विलुटदन्तर्मणिशिला खलात्कारव्याज क्षरदमृतधारा धमनयः। श्रुतिश्रेणीस्थेयः श्रुतिसुभगशिञ्जामुखरिताम् भजे मत्वां पद्मारमणचरणत्रायिणि परम्। श्रुतिश्रेणीस्थेयश्रुतिसुभगशिञ्जा मुखरिताम् भजेम त्वां पद्मारमणचरणत्रायिणि परम्। श्रुतिश्रेणीस्थेयश्रुतिसुभगशिञ्जा मुखरिताम् भजे मत्वां पद्मारमणचरणत्रायिणि परम्। न मुद्रा निद्राणद्रविणकणविश्राणनदशा विशालाहङ्कारं कमपि घनहुङ्कारपुरुषम्। न मुद्रा निद्राणद्रविणकणविश्राणनदशा विशालाहङ्कारं कमपि घनहुङ्कारपुरुषम्। न मुद्रा निद्राणद्रविणकण विश्राणनदशा विशालाहङ्कारं कमपि घन हुङ्कारपुरुषम्। तवैतत् श्रीरङ्गक्षितिपदिपदत्रायिणि नृणां भवत्यागश्चिन्ता रणरणकभङ्गाय रणितम्। तवैतश्रीरङ्गक्षितिपतिपदत्रायिणि नृणां भवत्यागश्चिन्ता रणरणकभङ्गाय रणितम्। तवैतत् श्रीरङ्गक्षितिपदिपदत्रायिणि नृणां भवत्यागश्चिन्ता रणरणकभङ्गाय रणितम्। शरीरे स्वं भावं प्रथयति यदा कर्णनवशात् न नः कर्णे भावी यममहिष घण्टा घनघनः। शरीरे स्वं भावं प्रथयति यदा कर्णनवशात् नः कर्णे भावी यममहिष घण्टा घणघणः। शरीरे स्वं भावं प्रथयति यदा कर्णनवशात् ननः कर्णे भावी यममहिष घण्टा घणघणः। परित्रस्ता पुण्यद्रवपतनवेगात् प्रथमतः शरद्भिः श्रीरङ्गक्षितिरमणपादावनिपदा तदा। परित्रस्ताः पुण्यद्रवपतनवेगात् प्रथमतः शरद्भिः श्रीरङ्गक्षितिरमणपादावनि तदा। परित्रस्ताः पुण्यद्रवपतनवेगात् प्रथमतः शरद्भिः श्रीरङ्गक्षितिरमणपादावनि तदा। विदामासुर्देवा बलिमथनसंरम्भमनघैः प्रणादैस्ते सद्यः पदकमलविक्रान्तिपिशुनैः। विदामासुर्देवा बलिमथन संरम्भम् अनघैः। संरम्भमनघैः। संरम्भमनघैः प्रणादैस्ते सद्भ्यः पदकमलविक्रान्तिपिशुनैः। विदामासुर्देवाः बलिमथन संभ्रमनगैः संरम्भमनघैः। संरम्भमनगैः संरम्भम् अनघैः संरम्भमनघैः संरम्भमनघैः। संरम्भमनगैः संरम्भमनगैः प्रणादैस्ते सद्यः पदकमलविक्रान्तिपिशुनैः। स्वेषु स्वेषु पदेषु किं नियमयस्यष्टौ दिशामीश्वरान् स्वैरालापकथाः प्रवर्धयसि किं त्रय्या सहासीनया। स्वेषु स्वेषु पदेषु किं नियमयस्वष्टौ दिशामीश्वरान् स्वैरालापकथा प्रवर्तयसि किं त्रय्या सहसीनया। सहासीनया। किं त्रय्या सहासीनया। स्वेषु स्वेषु पदेषु किं नियमयस्यष्टौ दिशामीश्वरान् स्वैरालापकतः प्रवर्तयसि किं त्रय्या सहासीनया। रङ्गेशस्य समस्तलोकमहितं प्राप्ता पदाम्भोरुहं मा भैषीरिति मामुदीरयसि वा मञ्जुस्वनैः पादुके। रङ्गेशस्य समस्तलोकमहितं प्राप्ता पदाम्भोरुहं मा भैषीरिति मामुदीरयसि वामञ्जुस्वनैः पादुके। रङ्गेशस्य समस्तलोकमहितं प्राप्ता पदाम्भोरुहं मा भैषीरिति मामुदीरयसि वा मञ्जुस्वनैः पादुके। रङ्गे देवि रथङ्गपाणिचरणस्वच्छन्दलीला सखी लोकस्पन्दितरम्यविभ्रमगतिस्प्रस्तावकं भावकम्। रङ्गे देवि रथाङ्गपाणिचरणस्वच्छन्दलीला सखी स्तोकस्पन्दितरम्यविभ्रमगतिप्रस्तावकं तावकम्। रङ्गे देवि रथाङ्गपाणिचरणस्वच्छन्दलीला सखी तोकस्पन्दितरम्यविभ्रमगतिप्रस्तावकं तावकम्। कालोपागतकालकिङ्करचमूहुङ्कारपारम्परी दुर्वारप्रतिमाबधूकमनघं त्वष्यामि शिञ्जारवम्। कालोपागतकालकिङ्करचमूहुङ्कारपारम्परी दुर्वारप्रतिवावधूकम् अनघं श्रोष्यामि शिञ्जारवम्। प्रतिवावधूकमनघं दूकम् अनघं दुर्वारप्रतिवावधूकमनघं श्रोष्यामि शिञ्जारवम्। कालोपागतकालकिङ्करचमूहुङ्कारपारम्परी दुर्वारप्रतिवावधूकमनघं श्रोष्यामि शिञ्जारवम्। त्वच्छिञ्जारवशर्करारससदा स्वादात् सताः मुन्मदा मातर्माधवपादुके बहुविधां प्रायः श्रुतिर्मुह्यति। त्वच्छिञ्जारवशर्करारससदा स्वादात् सतामुन्मदा मातर्माधवपादुके बहुविधां प्रायः श्रुतिर्मुह्यति। त्वच्छिञ्जारवशर्करारससदा स्वादात् सतामुन्मदा मातर्माधवपादुके बहुविधां प्रायः श्रुतिर्मुह्यति। सारासारसकृद्विमर्शन परिम्लानाक्षरग्रन्थिभिः ग्रन्थैस्त्वामिह वर्णयाम्यहमतः प्रासत्रपा वर्जितः। सारासारसकृद्विमर्शन परिम्लानाक्षरग्रन्थिभिः ग्रन्थैस्त्वामिह वर्णयाम्यहमतस्तासस्त्रपा वर्जितः। सारासारसकृद्विमर्शन परिम्लानाक्षरग्रन्थिभिः ग्रन्थैस्त्वामिह वर्णयाम्यहम् अतः त्रासत्रपा वर्जितः। तवाम्ब किल खेलतां गतिवशेन गर्भास्मनां रमारमणपादुके किमपि मञ्जुभिश्चिञ्जितैः। तवाम्भु किल खेलतां गतिवशेन गर्भाश्मनाम् रमारमणपादुके किमपि मञ्जुभिः सिञ्जितैः। तवाम्ब किल खेलतां गतिवशेन गर्भाश्मनां रमारमणपादुके किमपि मञ्जुभिः शिञ्जितैः। पदस्तुतिविदायिभिस्त्वदनुभावसिद्धान्तिभिः सयूथ्यकलहायितं श्रुतिशतं समापद्यते। पदस्तुतिविदायिभिस्त्वदनुभावसिद्धान्तिभिः सयोच्चकलहायितं श्रुतिशतं समापद्यते। पदस्तुतिविधायिभिः सयोत्यकलहायितं श्रुतिशतं समापद्यते। क्षिपति मणिपादरक्षेनादैर्नूनं समस्थितत्राणे रङ्गेश्वरस्य भवति रक्षापेक्षा प्रतीक्षणविलम्बम्। क्षिपति मणिपादरक्षे नादैर्नूनं समास्थितत्राणे रङ्गेश्वरस्य भवति रक्षापेक्षा प्रतीक्षणविलम्बम्। इति क्षिपति मणिपादरक्षे नादैर्नूनं समाश्रितत्राणे रङ्गेश्वरस्य भवति रक्षापेक्षा प्रतीक्षणविलम्बम्। इति नादपद्धति श्रीरङ्गनाथ दिव्यमणि चरणारविन्दयो समर्पयामि। श्रीरङ्गनाथ दिव्यमणि पादुकाभ्यां नमः। अथ पञ्चदश पद्धतिः रत्नसामा सामान्यपद्धतिः। श्रीरङ्गनाथ दिव्यमणि पादुकाभ्यां नमः। उदर्तिशस्ते रङ्गेन्द्र पादावनि बहिर्मणीन्। उदर्चिशस्ते रङ्गेन्द्रपादावनि बहिर्मणीन्। उदर्शिजस्ते रङ्गेन्द्रपादावनि बहिर्मणीन्। अन्तर्मणिरवं श्रुत्वा मन्ये रोमाञ्चिताकृतीन्। अन्तर्मणिरवं श्रुत्वा मन्ये रोमाञ्चिताकृतीन्। अन्तर्मणिरवं श्रुत्वा मन्ये रोमाञ्चिताकृतीन्। विदेहि शौरेर्मणिपादुके त्वम्। विधेहि शौरेर्मणिपादुके त्वम्। विधेहि शौरेर्मणिपादुके त्वम्। विपद्यमाने मयि रश्मिजालैः। विपद्यमाने मयि रश्मिजालैः। विपद्यमाने मयि रश्मिजालैः। आसीदतामन्तककिङ्कराणाम्। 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 वित्रासनान् वेत्रलताविशेषान्। वित्रासनान् वेत्रलताविशेषान्। मित्रासनान् वेत्रलताविशेषान्। मुकुन्दपादावनिमध्यनाढ्या। मुकुन्दपादावनिमध्यनाड्या। मुकुन्दपादावनिमध्यनाड्या। मूर्धन्यया निष्पततो मुमुक्षोः। मूर्धन्यया निष्पततो मुमुक्षोः। मूर्धन्यया निष्पततो मुमुक्षोः। आब्रह्मलोकादवलम्बनार्थम्। आब्रह्मलोकात् अवलम्बनार्थम्। आ ब्रह्मलोकात् अवलम्बनार्थम्। रत्नानि ते रश्मिगणं सृजन्ति। रत्नानि ते रश्मिगणं सृजन्ति। रत्नानि ते रश्मिगणं सृजन्ति। असूर्यभेद्यां रजनीं प्रजानाम्। असूर्यभेद्यां रजनीं प्रजानाम्। असूर्यभेद्यां रजनीं प्रजानाम्। आलोकमात्रेण निवारयन्ति। आलोकमात्रेण निवारयन्ति। आलोकमात्रेण निवारयन्ति। अमोघवृत्तिर्मणिपादरक्षे। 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 मुरद्विषो मूर्तिमती दया त्वम्। मुरद्विषो मूर्तिमती दया त्वम्। मुरद्भिषो मूर्तिमते दया त्वम्। रङ्गेशपादावनितावकानाम्। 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 रत्नोपलानां द्युतयः स्फुरन्ति। रत्नोपलानां द्युतयः स्फुरन्ति। रत्नोपलानां द्युतयः स्फुरन्ति। श्रेयः फलानां श्रुतिवल्लरीणाम्। श्रेयः फलानां श्रुतिवल्लरीणाम्। श्रेयः फलानां श्रुतिवल्लरीणाम्। उपघ्नशाखा इव निर्व्यपायाः। उपघ्नशाखा इव निर्व्यपायाः। उपघ्नशाखा इव निर्व्यपायाः। कस्यापि पुंसः कनकापगायाः। कस्यापि पुंसः कनकापगायाः। कस्यापि पुंसः कनकापगायाः। पुण्ये सलीलं पुलिने शयालोः। पुण्ये सलीलं पुलिनेशयालोः। पुण्ये सलीलं पुलिनेशयालोः। समीपवृत्तिर्मणिपादुके त्वम्। समीपरुद्धिर्मणिपादुके त्वम्। समीपवृत्तिर्मणिपादुके त्वम्। संवाहयन्तीव पदं करैः स्वैः। संहावयन्तीव पदं करैः स्वैः। संवाहयन्तेव पदं करैः स्वैः। दिदृक्षमाणस्य परं निधानम्। दिदृक्षमाणस्य परं निधानम्। दिदृक्षमाणस्य परं निधानम्। स्नेहान्विते योगदशा विशेषे। स्नेहान्विते योगदशा विशेषे। स्नेहान्विते योगदशा विशेषे। संवित्प्रदीपं मणिपादरक्षे। संवित्प्रदीपं मणिपादरक्षे। संवित्प्रदीपं मणिपादरक्षे। संवित्प्रदीपं सन्धुक्षयन्तीव मरीचयस्ते। सन्धुक्षयन्तीव मरीचयस्ते। सन्धुक्षयन्तेव मरीचयस्ते। समाधिभाजां तनुते त्वदीया। समाधिभाजां तनुते त्वदीया। समाधिभाजां तनुते त्वदीया। रङ्गेशपादावनिरत्नपङ्क्तिः। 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 स्थानं प्रयातुं तमसः परं तत्। स्थानं प्रयातुं तमसः परं तत्। स्थानं प्रयातुं तमसः परं तत्। प्रदीपकृत्यं प्रभया महत्या। प्रदीपकृत्यं प्रभया महत्या। प्रदीपकृत्यं प्रभया महत्या। बध्नासि रङ्गेश्वरपादरक्षे। बध्नासि रङ्गेश्वरपादरक्षे। बध्नासि रङ्गेश्वरपादरक्षे। मन्ये यथार्हं मणिरश्मिजालैः। मन्ये यथार्हं मणिरश्मिजालैः। मन्ये यथार्हं मणिरश्मिजालैः। सेवानतानां त्रिदशेश्वराणाम्। सेवानतानां त्रिदशेश्वराणाम्। सेवानतानां त्रिदशेश्वराणाम्। शेषापटीं शेखरसन्निकृष्टां। ಶೇಷಾಪಟೀಂ ಪಟೀಂ ಇದೆ. ನ? ಶೇಷಾಪಟೀಂ ಇದೆ, ಪತೀಂ ಮಾಡ್ಬೇಕಾ? ಪಟಿ ಪಟಿ. ಇಲ್ಲ, ಶೇಷಾಪಟೀಂ ಕರೆಕ್ಟ್, ಪರಿವಟ್ಟ ಶೇಷಾಪಟಿ ಅಂದ್ರೆ. ಶೇಷಾಪಟೀಂ ಶೇಖರ ಸನ್ನಿಕೃಷ್ಟಾಂ. ಶೇಷಾಪಟೀಂ ಶೇಖರಸನ್ನಿಕೃಷ್ಟಾಂ. ಈ ಪರಿವಟ್ಟ ಕೊಡೋದು ಯಾಕೆ? ಉದುವಟ್ಟು ಪರಿವಟ್ಟು. ಅವ್ರ ಮನೆ ಸೇವಾ ಅಂತ. ಸೇವರ ಸೇವೆ ಇಂಥವರು ನಡೆಸಿದ್ದಾರೆ ಇವತ್ತು. ಅವರಿಗೆ ಗೋಷ್ಠಿಯಿಂದ ಒಂದು ಆಶೀರ್ವಚನ. ಅದು it should be ಏನು ಬೇರೆಯವರಿಗೆ ಒಂದು ಪ್ರಚೋದನೆ, ನಾವು ಸೇವೆಯನ್ನು ಮಾಡೋಣ ಅಂತ ಮಾಡ್ಬೇಕು. ಅದಕ್ಕಾಗಿ ಇದನ್ನ ಕಟ್ಟಿ ಅವರು ಒಂದು ಗೌರವ ಕೊಡೋದು. ಅವ್ರ ಹೆಸರು ಹೇಳಿ ಹಳ್ಳಪ್ಪ ಅಂತಂದಾಗ ಏನಾದ್ರು ಒಂದು ಶಾಂತಿ ತಮಿಳ್ದು, ದಿವ್ಯ ಪ್ರಬಂಧದ್ದು ಇಲ್ಲ ವೇದದ್ದು ಒಂದು ಋಕ್ ಹೇಳಿ ಅವರಿಗೆ ಆಶೀರ್ವಚನವನ್ನು ತಿಳಿಸುವಂತದ್ದು. ಶೇಷವಸ್ತ್ರ, ಹಾಗೆ ಶೇಷವಸ್ತ್ರ ಎಂಬ ಪರಿವರ್ತ. ಈ ಕಲ್ಯಾಣೋತ್ಸವಕ್ಕೆ ಹೋದ್ರೆ ತಿರುಪತಿನಲ್ಲಿ ಶೇಷವಸ್ತ್ರ ಕೊಡ್ತಾರಲ್ಲ. ಉಡುತ್ತು ಕಳೆಯಿಂದ ನಿಂಪೀದಹವಾಡೆಯುಡತ್ತು ಕಲತ್ತದುಂಡು. ಭಗವಂತನಿಗೆ ಸಮರ್ಪಣೆ ಮಾಡಿ ಅದು ಶೇಷವಸ್ತ್ರವಾಗಿ, ನೀವೇನು ಹೊಸದಾಗ್ತದೆ ಈ ವಸ್ತ್ರ, ಒಂಚೂರು ಅರಿಶಿನ ಹಚ್ಚಿ ಭಗವಂತನ ಮುಂದೆ ಇಟ್ಟು ಅದು ಶೇಷವಸ್ತ್ರ ಭಗವಂತ ಧರಿಸಿದಾನೆ ಅಂತ ತಗೊಂಡ್ರೆ ಅದು ಸರಿಯಾದ ಮಾರ್ಗ. ಏನೇ ತಂದ್ರು ಕೂಡ ಮೊದಲು ಭಗವಂತನ ಸಂಭ್ರಮ ಮಾಡಲು. ಅದಕ್ಕೆ ಭಜಂತಿ ರಂಗೇಶ್ವರ ಪಾದರಕ್ಷೇ. ಭಜಂತಿ ರಂಗೇಶ್ವರ ಪಾದರಕ್ಷೇ. ಭಜಂತಿ ರಂಗೇಶ್ವರ ಪಾದರಕ್ಷೇ. ಕಲ್ಪಯಂತೋ ವಿವಿಧಾನ್ ಪುಮರ್ಥಾನ್. ಪ್ರಕಲ್ಪಯಂತೋ ವಿವಿಧಾನ್ ಪುಮರ್ಥಾನ್. ಪ್ರಕಲ್ಪಯಂತೋ ವಿವಿಧಾನ್ ಪುಮರ್ಥಾನ್. ಉದರ್ಚಿಷಶ್ಚಿಂತಯತಾಂ ಜನಾನಾಂ. ಉದರ್ಶಿ ಚಿಂತಯತಾಂ ಜನಾನಾಂ. ಉದರ್ಚಿಷಃ ಚಿಂತಯತಾಂ ಉದರ್ಚಿಷ ಚಿಂತ ಚತ್ವ ಸಂಧಿ ಅದಾವ. ಉದರ್ಚಿತಶ್ಚಿಂತಯತಾಂ ಜನಾನಾಂ. ಉದರ್ಚಿಷಶ್ಚಿಂತಯತಾಂ ಜನಾನಾಂ. ಉದರ್ಚಿಷಶ್ಚಿಂತಯತಾಂ ಜನಾನಾಂ. ಚಿಂತಾಮಣಿತ್ವಂ ಮಣಯಸ್ತ್ವದೀಯಾಃ. ಚಿಂತಾಮಣಿತ್ವಂ ಮಣಯಸ್ತ್ವದೀಯಾಃ. ಚಿಂತಾಮಣಿತ್ವಂ ಮಣಯಸ್ತ್ವದೀಯಾಃ. ನಾಥಸ್ಯ ದತ್ತೇ ನದರಾಜಕನ್ಯಾ. ನಾಥಸ್ಯ ಧತ್ತೆ ನದರಾಜಕನ್ಯಾ. ನಾಥಸ್ಯ ದತ್ತೇ ನದರಾಜಕನ್ಯಾ. ಪಾತುಂ ಶುಭಾನ್ ಪಾದನಖೇಂದುರಶ್ಮೀನ್. ಪಾತುಂ ಶುಭಾನ್ ಪಾದನಖೇಂದುರಶ್ಮೀನ್. ಪಾತುಂ ಶುಭಾನ್ ಪಾದನಖೇಂದುರಶ್ಮೀನ್. ಮಣಿಪ್ರಭಾಭಿಪ್ರತಿಪನ್ನ ಪಕ್ಷಾಂ. ಮಣಿಪ್ರಭಾಭಿಃ ಪ್ರತಿಪನ್ನ ಪಕ್ಷ್ಯಾಂ. ಮಣಿಪ್ರಭಾಭಿಃ ಪ್ರತಿಪನ್ನ ಪಕ್ಷಾಂ. ಲೀಲಾಚಕೋರೀಮಿವ ಪಾದುಕೆ ತ್ವಾಂ. ಲೀಲಾಚಕೋರೀಮಿವ ಪಾದುಕೆ ತ್ವಾಂ. ಲೀಲಾಚಕೋರೀಮಿವ ಪಾದುಕೆ ತ್ವಾಂ. ಜನಸ್ಯ ರಂಗೇಶ್ವರ ಪಾದುಕೆ ತ್ವಂ. ಜನಸ್ಯ ರಂಗೇಶ್ವರ ಪಾದುಕೆ ತ್ವಂ. ಜನಸ್ಯ ರಂಗೇಶ್ವರ ಪಾದುಕೆ ತ್ವಂ. ತಾನುಕಂಪಾ ಜನಯಸ್ಯ ಯತ್ನಾತ್. ಜಾತಾನುಕಂಪಾ ಜನಯಸ್ಯ ಯತ್ನಾತ್. ಜಾತಾನುಕಂಪಾ ಜನಯಸ್ಯ ಯತ್ನಾತ್. ಆಕೃಷ್ಯ ದೂರಾನ್ ಮಣಿರಶ್ಮಿಜಾಲೈಃ. आकृष्य दूरान् मणिरश्मिजालैः। आकृष्य दूरान् मणिरश्मिजालैः। ಅನನ್ಯ ಲಕ್ಷ್ಯಾಣಿ ವಿಲೋಚನಾನಿ। अनन्यलक्ष्याणि विलोचनानि। अनन्यलक्ष्याणि विलोचनानि। ರಂಗೇಶ ಪಾದಾವನಿತಾವಕೀನೈಃ। रङ्गेशपादावनितावकीनैः। रङ्गेशपादावनितावकीनैः। ಸ್ಪೃಷ್ಟಾಃ ಕದಾಚಿನ್ಮಣಿರಶ್ಮಿಪಾಶೈಃ। सृष्टा कदाचिन्मणिरश्मिपाशैः। स्पृष्टा कदाचिन्मणिरश्मिपाशैः। ಕಾಲಸ್ಯ ಘೋರಂ ನ ಭಜಂತಿ ಭೂಯಃ। कालस्य घोरं न भजन्ति भूयः। कालस्य घोरं न भजन्ति भूयः। ಕಾರಾಗೃಹಾಂತೇಷು ಕಶಾಭಿಘಾತಂ। कारागृहान्तेषु कशाभिघातम्। कारागृहान्तेषु कशाभिघातम्। ರತ್ನಾನಿ ರಂಗೇಶ್ವರ ಪಾದರಕ್ಷೆ। रत्नानि रङ्गेश्वर पादरक्षे। रत्नानि रङ्गेश्वरपादरक्षे। ಸದಾ ಸ್ಥಿತಾನ್ಯಪ್ರತಿಘೈರ್ಮಯೂಖೈಃ। त्वदाश्रितान्यप्रतिघैमयूखैः। प्रतिघैर्मयूखैः। त्वदाश्रि त्वदाश्रितान्यप्रतिघैर्मयूखैः। त्वदाश्रितान्यप्रतिघैर्मयूखैः। आसेदुषीणां श्रुतिसुन्दरीणां। आसेदुषीणां श्रुतिसुन्दरीणाम्। आसेदुषीणां श्रुतिसुन्दरीणाम्। वितन्वते वर्णनिचोललक्ष्मीं। वितन्वते वर्णनिचोललक्ष्मीम्। वितन्वते वर्णनिचोललक्ष्मीम्। निद्रारसप्रणयिनो मणिपादरक्षे। निद्रारसप्रणयिनो मणिपादरक्ष्ये। निद्रारसप्रणयिनो मणिपादरक्षे। लिङ्गेश्वरस्य सविधं प्रतिपद्यमानाः। रङ्गेश्वरस्य सविधं प्रतिपद्यमाना। रङ्गेश्वरस्य सविधं प्रतिपद्यमाना। शय्याफणीन्द्रमभितो भवती विधत्ते। शय्याफणीन्द्रमभितो भवती विधत्ते। शय्याफणीन्द्रमभितो भवती विधत्ते। रत्नांशुभिर्यवनिकामिव दर्शनीयाम्। रत्नां शुभिर्यवनिकामिव दर्शनीयाम्। रत्नांशुभिर्यवनिकामिव दर्शनीयाम्। सद्यस्त्वदुद्ग्रहदशा नमिताकृतीनाम्। सद्यस्त्वदुग्रहदशा नमिताकृतीनाम्। सद्यस्त्वदुद्ग्रहदशा नमिताकृतीनाम्। स्रस्तां सुखं निजरुचा मणिपादुके त्वम्। स्रस्रां शुकं निजरुचा मणिपादुके त्वम्। स्रस्तां शुकं निजरुचा मणिपादुके त्वम्। पद्मासहाय परिवारविलासिनीनाम्। पद्मासहाय परिवारविलासिनीनाम्। पद्मासहाय परिवारविलासिनीनाम्। तां शुकैरिव पयोधरमावृणोषि। पट्टां शुकैरिव पयोधरमावृणोषि। पट्टां शुकैरिव पयोधरमावृणोषि। देवस्य रङ्गवसतेः पुरतः प्रवृत्तैः। देवस्य रङ्गवसते पुरुषः प्रवृत्तैः। देवस्य रङ्गवसतेः पुरतः प्रवृत्तैः। उद्धूतविश्वतिमिरां मणिरश्मिजालैः। उद्धूतविश्वतिमिरां मणिरश्मिजालैः। उद्धूतविश्वतिमिरां मणिरश्मिजालैः। मन्ये मदीयहृदयायतनप्रवेश। मन्ये मदीयहृदयायतनप्रवेश। मन्ये मदीय हृदयायतन प्रवेश। ಮಂಗಳದೀಪಕಣಿಕಾಂ ಮಣಿಪಾದುಕೆ ತ್ವಾಂ. ಮಂಗಲ್ಯ ಅಂತಿದೆ. ಇಲ್ಲ, ಮಂಗಳ, ಮಂಗಳ ದೀಪ. ಮಂಗಳ ದೀಪ ಕಣಿಕಾಂ ಮಣಿಪಾದುಕೆ ತ್ವಂ. मङ्गलदीपकणिकां मणिपादुके त्वां ಮಮ. ಅವತೀರ್ಣ ಏನು? ಇಲ್ಲಿ ಮಾಂಗಲ್ಯ ದೀಪ ಕಣಿಕಾಂ ಅಂತಿದೆ ಈ ಬುಕ್ ಅಲ್ಲಿ. ಬೇಡ, ಮಂಗಳ ದೀಪ ಮಾಡಿ, ಮಾಂಗಲ್ಯ ದೀಪ ಅಲ್ಲ. ಸರಿ. ಮಂಗಳ ದೀಪ ಕಣಿಕಾಂ ಮಣಿಪಾದುಕೇತಂ. ನಿನ್ನ ಹೃದಯ ಎಂಬ ನೂತನ ಗ್ರಹವನ್ನ ಶ್ರೀ ರಂಗನಾಥನು ಪ್ರವೇಶಿಸುವ ಸಮಯದಲ್ಲಿ ಇಟ್ಟಂತ ಚಿಕ್ಕ ಮಂಗಲ ದೀಪ ಎಂದು ನಾನು ಭಾವಿಸ್ತೇನೆ. ರತ್ನ ಕಾಂತಿ ಇದು ಪದ್ಧತಿ. ಆ ಪಾದಕ್ಕೆ ಮಂಗಲ ಅಂತ ರತ್ನಗಳು, ಅದರ ಕಾಂತಿ ಹೇಗಿತ್ತು ಅಂದ್ರೆ, ಭಗವಂತ ಮನೆ ಒಳಗಡೆ ಬರಬೇಕಾದ್ರೆ, ಗೃಹ ಪ್ರವೇಶ ಆಗ್ಬೇಕಾದ್ರೆ ಹಾಗೆ ಚಿಕ್ಕ ಮಂಗಲದ ದೀಪಗಳಿಟ್ಟಂತೆ. ಸೊ ಮಾಂಗಲ್ಯ ಬರೋಲ್ಲ ಇದು. ಆಕೀರ್ಣ ರತ್ನ ನಿಖರ ಮಣಿಪಾದುಕೆ ತ್ವಾಂ. ಆಕೀರ್ಣ ರತ್ನ ನಿಖರಾಂ ಮಣಿಪಾದುಕೆ ತ್ವಾಂ. आकीर्ण रत्ननिकरां मणिपादुके त्वां. ರಂಗೇಶ್ವರಸ್ಯ ಲಲಿತಾಂ ವಿಪಣಿಂ ಪ್ರತೀಮಃ. ರಂಗೇಶ್ವರಸ್ಯ ಲಲಿತಾಂ ವಿಪಣಿಂ ಪ್ರತೀಮಃ. रङ्गेश्वरस्य ललितां विपणिं प्रतीमः. ಯತ್ ಸಂಸಯೇನ ಭವತಿ ಸ್ಥಿರ ಭಕ್ತಿ ಮೂಲ್ಯಂ. ಯತ್ ಸಂಶ್ರಯೇಣ ಭವತಿ ಸ್ಥಿರಭಕ್ತಿಮೂಲ್ಯಂ. यत्संश्रयेण भवति स्थिरभक्तिमूल्यम्. ಕೈವಲ್ಯಮತ್ರ ಜಗತಾಂ ಕ್ರಯ ವಿಕ್ರಯಾರ್ಥಂ. ಕೈವಲ್ಯಮತ್ರ ಜಗತಾಂ ಕ್ರಯ ವಿಕ್ರಯಾರ್ಹಂ. कैवल्यमत्र जगतां क्रयविक्रयार्हम्. ವ್ಯಂತುಂ ಕ್ಷಮಂ ಭಗವತೋ ಜಗದೀಶ್ವರತ್ವಂ. ವ್ಯಂಕ್ತುಂ ಕ್ಷಮಂ ಭಗವತೋ ಜಗದೀಶ್ವರತ್ವಂ. व्यङ्क्तुं क्षमं भगवतो जगदीश्वरत्वम्. ವಜ್ರಾಂಕುಶಧ್ವಜ ಸರೋರುಹ ಚಕ್ರ ಚಿಹ್ನಂ. ವಜ್ರಾಂಕುಶಧ್ವಜ ಸರೋರುಹ ಚಕ್ರಚಿಹ್ನಂ. वज्राङ्कुशध्वज सरोरुह चक्रचिह्नम्. ಆಶ್ಲಿಷ್ಯ ನಿರ್ಭರ ರುಚಿಂ ಮಣಿಪಾದುಕೆ ತ್ವಾಂ. ಆಶ್ಲಿಷ್ಯ ನಿರ್ಭರ ರುಚಿಂ ಮಣಿಪಾದುಕೆ ತ್ವಾಂ. आश्लिष्य निर्भररुचिं मणिपादुके त्वाम्. ಆಸೀದನಾಭರಣ ಸುಂದರಮಂಘ್ರಿ ಪದ್ಮಂ. ಆಸೀದನಾಭರಣ ಸುಂದರಮಘ್ರಿ ಪದ್ಮಂ. ಪಾದಂ ಅಂತ ಹಾಕ್ಬಿಟ್ಟಿದ್ದಾರೆ. ಪದ್ಮಂ. आसीदनाभरणसुन्दरमङ्घ्रिपद्मम्. ಭಗವಂತನ ಕಾಲ್ನಲ್ಲಿ ಇವನು ಬ್ರಹ್ಮ ಕಾಲ್ ತೊಳೆದಲ್ಲ, ಅದನ್ನೇ ಅವರು ಹೇಳಿದ್ರು. ಕದಾ ಪುನಃ ಶಂಕರಥಾಂಗ ಕಲ್ಪಕ ಧ್ವಜಾರವಿಂದಾಂಕುಶ ವಜ್ರ ಲಾಂಛನ ತ್ರಿವಿಕ್ರಮತ್ವ ಚರಣಾಂಬುಜ ದ್ವಯ ಮದೀಯ ಮೂರ್ಧಾನ ಮಲಂಕರಿಷ್ಯತಿ ಅಂತ. ಹಾಗೆ ಈ ಪಾದುಕೆನಲ್ಲೂ ಕೂಡ ಭಗವಂತನ ಪಾದುಕೆ ಆಗಿದ್ರಿಂದ ಅದರಲ್ಲಿ ವಜ್ರ, ಅಂಕುಶ, ಧ್ವಜ, ಚಕ್ರ ಈ ಎಲ್ಲ ಚಿಹ್ನೆಗಳು ಇದೆ. ಅಂಗ್ರಿ ಪದ್ಮ ಆಸೀದನಾಭರಣ ಅದು. ರತ್ನ ಪ್ರಭಾ ಪಟಲ ಚಕ್ರ ಮನೋಹರಾತ್ಮಂ. ರತ್ನ ಪ್ರಭಾ ಪಟಲ ಚಕ್ರ ಮನೋಹರಾ ತ್ವಂ. रत्नप्रभापटलचक्रमनोहरा त्वम्. ಪದ್ಮಾರುಣಂ ಪದಮಿದಂ ತ್ವಯಿ ರಂಗಭಕ್ತೋ. ಪದ್ಮಾರುಣಂ ಪದಮಿದಂ ತ್ವಯಿ ರಂಗಭರ್ತುಃ. पद्मारुणं पदमिदं त्वयि रङ्गभर्तुः. ಮನ್ಯೇ ತದೇತದುಭಯಂ ಮಣಿಪಾದರಕ್ಷೇ. ಮನ್ಯೇ ತದೇತದುಭಯಂ ಮಣಿಪಾದರಕ್ಷೇ. मन्ये तदेतदुभयं मणिपादरक्षे. ಚಕ್ರಾಬ್ಜಮಂಡಲಮಕಿಂಚನ ರಕ್ಷಣಾರ್ಥಂ. ಚಕ್ರಾಬ್ಜಮಂಡಲ ಕಿಮಕಿಂಚನ ರಕ್ಷಣಾರ್ಥಂ. चक्राब्जमण्डलमकिञ्चन रक्षणार्हम्. ಶ್ರೀರಂಗನಾಥ ದಿವ್ಯಮಣಿ ಪಾದಕಾಭ್ಯಾಂ ನಮಃ. 500 ಶ್ಲೋಕ ಆಯ್ತು. ಈ ಜಾಗದಲ್ಲಿ ನಿಲ್ಸ್ಕೋಣ. ಕವಿತಾರ್ಕಿಕ ಸಿಂಹಾಯ ಕಲ್ಯಾಣ ಗುಣಶಾಲಿನಿ ಶ್ರೀಮತೆ ವೆಂಕಟೇಶಾಯ ವೇದಾಂತ ಗುರವೇ ನಮಃ. ಆದಿದ್ವಿಪ ಶಿರೋಭಂಗ ಪಂಚಾಂಗ ಪರಾಕ್ರಮ. ವೆಂಕಟನಾಥಾರ್ಯಶ್ಚಿರಂ.